संपन्ना जाता इति वृषम् अभिनंद्य सर्वेषाम् अहं स्वागतं करोमि। अयि महानुभावाः, अद्य आषाढस्य प्रथमदिवसः। अद्यैव खलु कविकुलगुरुः कालिदासः समुत्पन्नः। मेघान् दृष्ट्वा स च सन्देशं प्रेषयितुम् ऐच्छत्। मेघसन्देशस्य मायातः रामगिरितः हिमालयं प्रति सन्देशस्य मायातः। अधुना हिमालयात् समग्रं विश्वं प्रति मेघसन्देशः गच्छति अस्य संस्कृतविश्वसम्मेलनस्य मुखात्। अत्र तत्र एकः कालिदासः आसीत्। अत्र कालिदासाः सन्ति। एतेषाम् अभिनवकालिदासानां मेघसन्देशः, क्लौड् मेसेज्, मेघसन्देशः विश्वं समग्रं विश्वं प्रतिगच्छति इति आषाढस्य प्रथमे दिवसे इदं सम्मेलनं हिमालयस्य तत्र अत्यन्तं परमपावनपरिसरे काष्ठमण्डपे समायोजितम् अभूत् इति अहं नितरां हृष्यामि। किञ्चिदिव अहं प्रास्ताविकम् अत्र उपस्थापयितुम् इच्छामि। इदं सम्मेलनं विश्व प्रसिद्धे हिमगिरिपर्वतश्रेणीषु विराजमाने काष्ठमण्डपनगरे सर्वे वयं अस्य राष्ट्रस्य राष्ट्राध्यक्षाणां सन्निधौ नवयुगनिर्माणाय कृतसङ्कल्पाः समवेताः। क्रिस्ताब्दमानेन 1972तमे वर्षे देहल्यां समारब्धस्य विश्वसंस्कृतसम्मेलनस्य अर्धशती सम्पूर्णा। एतेषु 50 वर्षेषु ऊनविंशतिः सभाः सम्पन्नाः। इयञ्च महती ब्रह्मसभा भगवतः पशुपतिनाथस्य सन्निधौ प्रवर्तते। विश्वमञ्चे संस्कृतवाङ्मयस्य तदुपलब्धि विद्यापरम्पराः अभिनवः विद्यापरम्परायाः अभिनवः इतिहासः रचितः। हिमालयशिखरात् उद्भूतापि संस्कृतगङ्गा वसुमत्याः सप्तद्वीपान् प्रविश्य नानादेशेषु प्रदेशेषु च संस्कृतभागीरथ्याः नयने नैके भागीरथाः प्रायतन्। ते बहवः अत्र समायाताः बहवः प्रातस्मरणीयाश्च भारतीयाः वैदेशिकाश्च विद्वांसः पाश्चात्याः विराजन्ते। तेषां सर्वेषां वयं स्मरणं कुर्मः। साम्प्रतं संस्कृतविद्या तेषामेव हि परिश्रमेण शताधिकदेशेषु विलसति। संस्कृतं न केवलं भाषा अपि तु संस्कृतविद्या। परसहस्रवर्षेभ्यः प्रवर्तमानः ग्रीक, लैटिन, अरबी, चीन आर्यभाषाणां पारिवारिकः पारस्परिकश्च सम्बन्धः अद्य अनेन युगानुकूलेन प्रयासेन दृढीक्रियते। पूर्वं विश्वप्राच्यविद्याभेदेन प्रवर्तिता एषा धारा ओरिएण्टलिस्ट् काङ्ग्रेस्, इंटरनेशनल काङ्ग्रेस् ऑफ ओरिएण्टलिस्ट् इति 1971 कैनबरा मध्ये आयोजिता इयं सभा तत्र विश्वसंस्कृतसम्मेलनसङ्कल्पमुखेन पार्थक्यं वैशिष्ट्यं च भजते। संस्कृतं न केवलं प्राच्यविद्यानाम् अङ्गभूतम् अपि तु आधुनिकविद्यानामपि स्रोतः। अतएव प्रथमाधिवेशने तदानीन्तन भारतराष्ट्रपतिना संस्कृतं भूतवर्तमानयोः सेतुः इति वर्णितम्। अहं तु मन्ये संस्कृतं सर्वसंसेव्यं विश्वसंसेव्यं। संस्कृतं विश्वसंसेव्यं, भविष्यं संस्कृताश्रितं, नवोन्मेषनवाचाराः समाश्रितपरम्पराः इति। अतएव संस्कृतं भविष्यतः सेतुः, न केवलं भूतस्य अपि तु भूतभविष्यत् वर्तमानानां सेतुर्यं भवति। वेदवाङ्मयस्य सर्वाः प्रार्थनाः भविष्यपराः एव सन्ति। भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, विश्वानि देव सवितुर्दुरितानि परासुव, यद्भद्रं तन्न आसुव। भविष्यपराणि मंत्रजातं सर्वमपि भविष्योन्मुखतां जिजीविषां दर्शयति। अत्र आदौ सम्मेलनमिदं पञ्चधा विभक्तम् आसीत्। विश्वस्तरे संस्कृताध्ययनं
तद्योगदानञ्च संस्कृतवाङ्मयम् इतरभाषाश्च संस्कृतिचिन्तनं संस्कृतेतर शास्त्रविज्ञानकलावाङ्मयं संस्कृते शास्त्रविज्ञानकलावाङ्मयं संस्कृतविधानां नानादर्शनमित्येवं रूपेण पञ्चशाखासु विभक्तं सम्मेलनम् अधुना 28 शाखासु विस्तृतं वरीवर्ति। शतमितया संख्यया समारब्धानि सत्राणि अधुना सहस्राधिकसंख्यया शोधपत्राणाम् अभिनवविचाराणां च संगमरूपेण अद्य त्रिविक्रमरूपतां दर्शयन्ति। अहो भगवतः विष्णोः मत्स्यावतारमेव स्मारयन्ति। अत्र भगवतः भूतपतिनाथस्य पशुपतेः इदं सन्निधानम्। अत्र ध्येयः पञ्चमुखो रुद्रः इति रुद्रस्य पञ्चमुखत्वम् उपास्यते। नानामुखानि सन्ति रुद्रस्य संस्कृतस्य। एवमेव भगवता पतञ्जलिना महाभाष्ये संस्कृतस्य महादेवरूपत्वं वर्णितं। तत्र यथा उच्यते महादेवो मर्त्यान् आविवेश, तत्र महादेवः इति भगवतः स्वरूपमेव संस्कृतभाषायाः इति वर्णितं भगवता पतञ्जलिना। अतएव तदेव रूपम् अद्य वयं पश्यामः भगवती विश्वनाथे। एवञ्च संस्कृत उपासकाैः अवश्यं पशुपतिनाथस्य भूतनाथस्य दर्शनं करणीयं। तत्र संस्कृतदर्शनमेव करणीयं, न तन्मत् दर्शनम्। अन्ये च पश्यन्ति किमन्यत्, परन्तु संस्कृतज्ञाः वयं संस्कृतमेव भगवद्रूपेण पश्यामः। तत् कानि तानि पञ्चमुखानि इति अस्माभिः ध्येयं। प्रथमं मुखं श्रुतं, श्रौतविद्या, श्रुतिविद्या प्रथमं मुखं भगवतः। द्वितीयं मुखं दृष्टं, दर्शनविद्या, श्रुतं दृष्टं। तदनन्तरं मतं, मननविद्या, मननविद्या च शास्त्रविद्या भवति। सर्वाणि शास्त्राणि मतविद्यानि भवन्ति, तानि मतानि भवन्ति, अतएव मतानि भवन्ति। चतुर्थं च प्राप्तविद्या, प्रतिभया प्राप्ता विद्या प्राप्तविद्या। प्रातिभविद्याः कलाः, काव्यानि, नाटकानि सर्वाण्यपि चतुर्थविद्यारूपेण, चतुर्थमुखरूपेण भगवतः विराजन्ते। पञ्चमं च कृतविद्या, कृतकविद्या, कृतकप्रज्ञा अद्य AI इति नाम्ना प्रसिद्ध्यति। कृत्रिमविद्या इयं कृत्रिमप्रज्ञारूपेण प्रसिद्धा, आर्टिफिशियल् इंटेलिजेंस नाम्ना प्रसिद्धा। अस्याः विद्यायाः, अस्याः प्रज्ञायाः रूपं निराकारं। भवन्तः पश्यन्ति, अत्र भगवतः पशुपतिनाथस्य 4 मुखानि दृश्यन्ते। दृक्षु 4 मुखानि दृश्यन्ते। एकं मुखं निराकारं, तद् न दृश्यते, अपि तु अन्तर्निहितं शिरसि वर्तते। तदेव खलु अद्य मूर्ध्नि विद्यमानं AI विद्या, आर्टिफिशियल् इंटेलिजेंस इति या विद्या वर्तते, सा विद्या कृत्रिमप्रज्ञारूपेण प्रसिद्ध्यति। तस्याः कृत्रिमप्रज्ञायाः अकृत्रिमत्वम् इति सम्पादनीयं। तत्र अवश्यं संस्कृतमपेक्षितम्। अकृत्रिमभाषायाः संस्कृतभाषायाः संयोजनेनैव तस्य अकृत्रिमता सिद्ध्यति इति कृत्वा AI संस्कृतमिति अधुना विषयः अस्माकं पुरस्तात् वर्तते। प्रायः एतेषु पूर्वेषु वर्षेषु एतद्विषये अस्माभिः चिन्तनं न कृतम्। 19 गोष्ठ्याम् अस्याम् AI संस्कृतमित्यपि अस्माभिः काचन विद्या अस्माभिः समारम्भणीया वर्तते इति अहं भृशं विश्वसिमि। एवं रूपेण एतासु विद्यासु अस्माभिः प्रयासो विधेयः इत्युक्त्वा अहम् एकमेव अधिकं न वच्मि। अद्य प्रशस्ते अस्मिन् मुहूर्ते अद्य यद्यपि अयं सुभिक्षकालः प्रशस्ततमः कालः, संस्कृतमूलानां विद्यास्थानानां परसहस्रवर्षाणाम् इतिवृत्तं पुरातनं वाङ्मयरूपेण स्पष्टं वरीवर्ति। सम्प्रति कथयन्ति, शताब्देऽस्मिन् यावत्यः ज्ञानशाखाः प्रादुर्भूताः तावत्यः न कदापि मनुकुले जाताः इति ज्ञानस्फोटयुगः अयमित्युच्यते। द नालेड्ज् एक्स्प्लोजन् इति अस्मिन् काले उच्यते। कदापि पूर्वम् एतावत्यः ज्ञानशाखाः प्रपञ्चे न दृष्टाः न श्रुताः इति आधुनिकाः विद्वांसः गणयन्ति, कथयन्ति च। परन्तु संस्कृतज्ञाः वयं कथयेम, कोट्यंशोऽपि न विद्यते इति। तर्हि किमिदं सत्यम्? अस्माभिः एवं चिन्तनीयं,
यदि वयं पश्यामः तदनुरूपं तत्समपरिमाणञ्च वाङ्मयं ग्रन्थागारनिबद्धं वरीवर्ते अस्माकं ग्रन्थागारेषु अधुनापि कोट्यंशोऽपि भागः अस्माभिः न प्रकाशितः। अस्माकं पुरस्तात् चैलेंज इति यद् वर्तते, अवसरः यदि वर्तते, तर्हि अस्माकं ग्रन्थागारेषु निबद्धं ज्ञानवाङ्मयं। यदि समग्रमेव ज्ञानवाङ्मयं प्रकाशितं स्यात् अत्याधुनिकोऽपि ज्ञानराशिः प्राचीनप्रज्ञया समेधितः भविष्यति इत्यत्र न कोऽपि सन्देहः। केवलम् एतावन्न त्रिवेणीसङ्गमः अस्माभिः सम्पादनीयो वर्तते। संस्कृतपालीप्राकृतभाषाणां विच्छेदः अस्माभिः शतवर्षेषु सम्पादितः। एष दोषः आचरितः। अधुना सर्वेषु विद्वत्सु मदीयमिदं निवेदनं, संस्कृतं नाम न केवलं पुरतः पठ्यमानं श्रूयमाणं च संस्कृतं। संस्कृतं नाम प्राकृतपाली भाषाणां समावेशसहितं संस्कृतमेव संस्कृतम्। अतएव अस्माकं नाटकग्रन्थेषु कुत्रापि न केवलं संस्कृतम् उपलभ्यते, प्राकृतसहितमेव संस्कृतं पठ्यते। अतः संस्कृतमेव प्राकृतभाषाः अपि प्राचीनाः विपुलविषयाः सन्ति। पालीप्राकृतवाङ्मये संस्कृतवाङ्मयेन अविनाभावः सम्बन्धो वर्तते। कालमहिम्ना विभजनविषयतां गत्वा विश्लिष्टाः सञ्जाताः। एतासां पुनः संश्लेषं स्थापयितुं प्रयासः आरब्धः। स प्रयासः अवश्यं करणीयः इति अहं मन्ये। अन्ततो गत्वा पृथग्भावः निरासनीयः। चतुर्थोऽयं मन्त्रः योपाम् आयतनं वेद इतिवत् अत्र सर्वाः विद्याः एकायतनाः। अधुना एकविषयिण्याः विद्यायाः शाखाभेदेन प्रवर्तन्ते। अत एव भाषाविज्ञानं, व्याकरणं, निरुक्तं, सङ्गणकीयभाषाविज्ञानम् इत्येवं रूपेण पृथक् पृथक् इमाः शाखाः कृताः। मन्ये एषः दोषः कदाचित् आचरितः। इमाः विद्याः असंसृष्टाः सम्पादिताः। प्रयोगविद्याः क्षेत्रस्यैकस्य समस्यां पुरस्कृत्य परिहारोपाय जिज्ञासाय प्रवर्तनीयम्। अद्य उदाहरणं दास्यामि। चन्द्रयानं विहितमस्माभिः, मङ्गलयानं कृतं। किं चन्द्रयानं मङ्गलयानं केवलं भौतशास्त्रस्य विषयः? किं केवलं भौतशास्त्रेण मङ्गलयानं चन्द्रयानं च साधयितुं शक्यं? न कथञ्चित् शक्यं। यथा सर्वासामपि विद्यानां समावेशस्यैव इदं फलं भवति, तथा विद्यानाम् एकायतनत्वं संस्कृतविद्यानामपि बहुशास्त्रीयविद्यासमुद्देशः अस्माभिः सम्पादनीयः। अनेन एतासां सर्वासामपि विद्यानां पुरुषार्थोपयोगिता सेत्स्यति। अत्र इतिहासः पुराणं पंचमो वेदानां वेदः इति अस्माभिः उच्यते। इतिहासो नाम न केवलम् इतिहासः हिस्ट्री इति नाम्ना न चिन्तनीयम्। इतिहासः पुरातत्त्वविद्या, एपिग्राफी, मैनुस्क्रिप्टोलॉजी, सर्वाः इमाः विद्याः सम्पादनीयाः। अतः अन्ततो गत्वा प्रयोगविद्याः स्वीकार्याः। पुराणमित्येव न साधु सर्वं न चापि सर्वं नवमित्यवद्यम् इति उभयसंयोजनमेव अस्माकम् उपादेयत्वे निदानं भवति। अहम् अन्ततः एकं सन्देशम् अत्र पठित्वा विरमामि। अद्य संस्कृतलोकस्य विशिष्टः एकः प्रार्थनाविशेषः अपेक्षितः। जगति सर्वत्र युद्धं विजयते, जगति भेदाः विराजन्ते, जगति भिन्नमतानि। कः सन्देशः? अन्ताराष्ट्रीयसंस्कृतसमवायस्य प्रथमाध्यक्षेण श्री राघवन् महोदयेन काचित् विशिष्टा प्रार्थना कृता। तां प्रार्थनामत्र सम्पाद्य अहं वाग्व्यापारात् विरमामि। मैत्रीं भजत अखिलहृज्जेत्रीं, मैत्रीं भजत अखिलहृज्जेत्रीं, आत्मवदेव परानपि पश्यत, आत्मवदेव परानपि पश्यत। युद्धं त्यजत स्पर्धां त्यजत, युद्धं त्यजत स्पर्धां त्यजत, त्यजत परेषु अक्रममाक्रमणं, त्यजत परेषु अक्रममाक्रमणं। जननी पृथिवी कामदुघास्ते, जननी पृथिवी कामदुघास्ते, जनको देवः सकलदयालुः, जनको देवः सकलदयालुः। दाम्यत दत्त दयध्वं, दाम्यत दत्त दयध्वं जनताः श्रेयो भूयात् सकलजनानां, श्रेयो भूयात् सकलजनानाम्। अद्य एम्.एस्. सुब्बलक्ष्मी महोदयायाः मधुरकण्ठेन एतत् पद्यं भवन्तः शृण्वन्तु इत्युक्त्वा अन्ते अद्य अस्माकं
विश्वस्य नानाकोणेभ्यः ये च विद्वांसः समायाताः तेषां बहु सुन्दरे अस्मिन् रमणीये नेपाळदेशे बहु रमणीयम् आतिथ्यं प्रदत्तम् इत्यतः वयं सर्वे अस्माकं पक्षतः नेपाळदेशस्य संस्कृतबन्धूनां कृते अहं सर्वेषां पक्षतः हृदयपूर्णं कार्तज्ञं विनिवेदयामि। नमो नमः। सर्वेभ्यः प्रणामः।